नमस्ते प्रिय प्रेक्षक अत्र मेल्पत्तूर् नारायण भट्टवादेन विरचितात् श्रीमन्नारायणीयात् ब्रह्मणः तवः भुवन निर्मितिश्च इति नवमदशकात् समुद्धृतः द्वितीयः श्लोकः अहमत्र पठामि। महार्णवविघूर्णिदं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महदि निस्सहायो ह्यहं कुतस्त्विदमम्बुजं समजनीति चिन्तामगात्। अथ श्लोकस्य पदच्छेदः महार्णवविघूर्णिदं कमलम् एव तद् केवलं विलोक्य तदुपाश्रयं तव तनुं न आलोकयन् कः एष कमलोदरे महदि निस्सहायः हि अहं कुतस्विद् इदम् अम्बुजं समजनि इति चिन्ताम् अगात्। अथ श्लोकस्य अन्वयः महार्णवविघूर्णिदं तद् कमलं केवलमेव विलोक्य तदुपाश्रयं तव तनुं तु न आलोकयन् महदि कमलोदरे निस्सहायः हि एष अहं कः इदम् अम्बुजं कुतस्विद् समजनि इति चिन्ताम् अगात्। अथ श्लोकस्य अस्य सारांशः भवतः शृण्वन्तु। महासागरे केवलं चाञ्चल्यमानं कमलं विलोक्य अस्य आधारभूतं भवन्तम् अदृष्टञ्च सः ब्रह्मा बृहत् कमले एकाकी भूत्वा अहं कः अस्य कमलस्य उद्भवः कस्मात् अजायत इति चिन्ताम् अकुर्वन् अवर्तत। धन्यवादः।